भवति यत् वैयाकरणभूषणं भूषणसारः इति ग्रन्थः। तस्य ग्रन्थस्य स्वरूपमपि अस्माभिः दृष्टं यत् अस्मिन् ग्रन्थे वैयाकरणमतोन्मज्जनम् इति ग्रन्थे याः श्लोकाः ये श्लोकाः उक्ताः याः कारिकाः उक्ताः तेषां श्लोकानां व्याख्यानं प्रकृतग्रन्थे कौण्डभट्टेन क्रियते इति अस्माभिः तत्र दृष्टम्। पुनः अस्मिन् ग्रन्थे 14 प्रकरणानि भवन्ति। तत्र धात्वर्थप्रकरणं लकारार्थप्रकरणम् इति आद्यं प्रकरणद्वयं तयोः विचारः अधुना अस्माभिः पठ्यते इति सर्वम् अस्माभिः दृष्टम्। किञ्च ग्रन्थस्य मङ्गलश्लोकः एकः दृष्टः अपि आसीत्। शनिवासरे अस्माभिः पठितमासीत्। तस्य किञ्चित् रिविजन् कुर्मः, पुनः अग्रे गच्छामः। एकवारं तत्र मङ्गलश्लोकः प्रथमः अस्ति। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते इति प्रकृतश्लोके ग्रन्थकारः विष्णोः स्तुतिं करोति। गौरीरमणरूपिणं श्रीलक्ष्मीरमणम् अहं नौमि। गौरीरमणः ईश्वरः परमेश्वरः भवति। तस्य रूपं यः धरति गौरीरमणरूपिणं श्रीलक्ष्मीरमणं तन्नाम परमेश्वरः विष्णुः। अनयोर्मध्ये भेदः नास्ति। विष्णोः अपरं रूपं भवति परमेश्वरः, परमेश्वरस्य अपरं रूपं भवति विष्णुः। अतः गौरीरमणरूपिणं श्रीलक्ष्मीरमणं श्रीलक्ष्म्याः रमणः विष्णुः तम् अहं नौमि। ग्रन्थकारः कौण्डभट्टः सर्वादौ नमस्कारं करोति। यतः स्फोटरूपं सर्वं जगत् विवर्तते। यतः यस्मात् कारणात् यस्मात् हेतोः स्फोटरूपं सर्वं जगत् विवर्तते। तत्र अस्माभिः उक्तमासीत् वैयाकरणैः स्फोटाख्यः कश्चन शब्दः स्वीक्रियते। शब्दब्रह्मा इति कथ्यते। शब्दब्रह्मणः साक्षात्कार एव व्याकरणस्य प्रमुखं लक्ष्यं भवति। यतोहि अयं प्रपञ्चः किं शब्दब्रह्मात्मकः अस्ति। तस्य साक्षात्कारः एव व्याकरणस्य प्रमुखं लक्ष्यं भवति। तस्यैव सत्यत्वं तादृश शब्दब्रह्मणः एव सत्यत्वम्। एकवारं तस्य साक्षात्कारः एव व्याकरणस्य परमं लक्ष्यं भवति। शब्दब्रह्मणः किञ्च तस्यैव सत्यत्वं शब्दब्रह्मणः एव सत्यत्वं। तर्हि अस्माकं कृते अस्मिन् जगति पदार्थाः दृश्यन्ते खलु, तस्य का गतिः इति चेत् तादृशशब्दब्रह्मणः विवर्तभूताः इमे पदार्थाः भवन्ति। घटः पटः इत्यादि ये पदार्थाः भवन्ति ते सर्वेपि पदार्थाः शब्दब्रह्मणः विवर्तभूताः। विवर्तशब्दः अत्र प्रयुक्तः अस्ति। विवर्तः परिणामः विवर्तः इति उत्पत्तिः द्विधा भवति। तात्विकः अन्यथा भावः परिणामः भवति, अतात्विकः अन्यथा भावः विवर्तः भवति। यत्र विवर्तः इति कथ्यते तत्र असत्यत्वम् असत्यपरिवर्तनं मिथ्यापरिवर्तनम् इत्यर्थः। तत्र यत् परिवर्तनं जायते तत्र सत्यत्वं नास्ति इत्यर्थः वक्तुं शक्यते यदि विवर्तवादः स्वीक्रियते। प्रकृते अस्माभिः विवर्तवादः स्वीकृतः। शब्दब्रह्मणः विवर्तभूताः इमे पदार्थाः। यदि विवर्तवादः स्वीक्रियते तदानीम् एतेषां प्रपञ्चे उपलभ्यमानानां पदार्थानाम् असत्यत्वं तेन ध्वन्यते, मिथ्यात्वं ध्वन्यते। सत्यत्वं तावत् शब्दब्रह्मणः एव। तदेव अत्र ग्रन्थकारः कथयति। यतः यस्मात् हेतोः यस्मात् कारणात् स्फोटरूपं सर्वं जगत्
स्फोटरूपं सर्वं जगत् विवर्तते स्फोटाख्य शब्दब्रह्मणः एव सत्यत्वम् तादृश शब्दब्रह्मणः विवर्तभूतः एषः अर्थः एषः प्रपञ्चः यतः यस्मात् कारणात् स्फोटरूपं सर्वं जगत् विवर्तते ಆ ಶಬ್ದ ಬ್ರಹ್ಮನಿಂದ ಪರಿವರ್ತನೆಗೊಳ್ಳಿಕ್ಕೆ ಕಾರಣ ಈ ವಿಷ್ಣು ಯತಃ ಯತಃ ಅಂತ ಹೇಳಿದ್ರೆ ವಿಷ್ಣು ಸೊ ವಿಷ್ಣುವಿನ ಕಾರಣದಿಂದ ಶಬ್ದ ಬ್ರಹ್ಮವೇ ಈ ಪದಾರ್ಥ ರೂಪದಿಂದ ನಮಗೆ ಕಾಣಿಸುತ್ತದೆ ಹಾಗೆಂದ ಮಾತ್ರಕ್ಕೆ ಏತೇಷಾಂ ಪದಾರ್ಥಾನಾಂ ಸತ್ಯತ್ವಂ ಅಸ್ಮಾಭಿಃ ನೈವ ಸ್ವೀಕರ್ತವ್ಯಂ ಏತೇಷಾಂ ಮಿಥ್ಯಾತ್ವಮೇವ ಸತ್ಯತ್ವಂ ತು ಶಬ್ದ ಬ್ರಹ್ಮಣಃ ಏವ अतः शब्द ब्रह्मणः साक्षात्कारः एव व्याकरणशास्त्रस्य प्रमुखं लक्ष्यं भवति इति अंशः अपि अस्मिन् श्लोके निगदितः अस्ति। स्फोटः स्फोटरूपं नाम स्फोट इत्येव शब्दः स्फोट इति एकं कान्सेप्ट् वैयाकरणैः स्वीकृतं किञ्चित् कान्सेप्ट् अस्ति तस्य पर्यायशब्दाः न सन्ति शब्द स्फोटः इज इक्वल टू शब्दः सः शब्दः ध्वन्यात्मकः इति नैयायिकाः वदन्ति किन्तु वैयाकरणास्तावत् स्फोटः इति पर्टिक्युलर् शब्दः स्फुटति अर्थः अस्मात् तत्र व्युत्पत्तिः अपि अस्ति स्फोटशब्दे किन्तु स्फोट इति कश्चन शब्दः केवल वैयाकरणैः स्वीक्रियते परिवर्तते परिवर्तनम् अतः अत्र उत्पत्तिः द्विधा इति उक्तं खलु परिणामः विवर्तः विवर्तवादस्य ध्वननार्थं विवर्तते इति शब्दः प्रयुक्तः परिणमते इति न उच्यते परिणमते इति यदि उच्यते चेत् अर्थाः प्रपञ्चे ये अर्थाः पदार्थाः दृश्यन्ते तेषां सत्यत्वं स्यात् अतः परिणमते परिवर्तते इति न उच्यते विवर्तते इति उच्यते विवर्तते इति उक्तत्वात् तत्र विवर्तवादः इति वक्तुं शक्यते एतत् तत्र स्थापयति अत्र सन्देहाः सन्ति वा अन्यथा अग्रे गच्छामः इत्थञ्च प्रकृतश्लोकेन ग्रन्थकारः विष्णोः स्तवनम् अत्र करोति पुनः द्वितीयः अपि मङ्गलश्लोकः तेन कथितः अस्ति कः सः इति चेत् यदि पुस्तकम् अस्ति चेत् पुस्तकं पश्यन्तु अन्यथा अत्र स्क्रीन् मध्ये दृश्यते अशेष फलदातारं भवाब्धितरणे तरिं शेषार्थ लाभार्थम् एकवारं शेषार्थ लाभार्थम् दोषः कृतः शेषार्थ शेषार्थ लाभार्थं प्रार्थये शेषभूषणम् अशेष फल दातारं भवाब्धितरणे तरिं शेषार्थ लाभार्थं प्रार्थये शेषभूषणम् अत्र कस्य स्तवनमस्ति अस्मिन् श्लोके ग्रन्थकारः कं स्तौति कस्याः कृते नमस्कारं करोति पतञ्जलेः शिवस्य शेषभूषणं परमेश्वरस्य कृते नमस्कारम् अत्र करोति अस्मिन् श्लोके ग्रन्थकारः करोति शेषभूषणं प्रार्थये शेषः भूषणं यस्य शेषः आदिशेषः सः भूषणं यस्य भूषणं नाम अलङ्कारः अलङ्कारत्वेन यस्य वर्तते कस्य वर्तते परमेश्वरस्य वर्तते अतः तादृशशेषभूषणं प्रार्थये कुतः प्रार्थये प्रकृते अहं परमेश्वरस्य कृते नमस्कारं करोमि तस्य कृते प्रार्थनाम् अहं निवेदयामि कुतः निवेदयामि इति चेत् अशेष फलदातारं भवाब्धितरणे तरिं शेषभूषणं शेषार्थलाभार्थं प्रार्थये
शेषा शेषार्थ लाभार्थम अहम प्रार्थये। अत्र शिवस्य शेषभूषणम् इति शब्देन परमेश्वरः स्वीक्रियते। तस्य विशेषणद्वयम्। किमिति विशेषणद्वयम्? अशेषफलदातारम् इति एकं विशेषणम्, भवाब्धितरणे तरिम् इति द्वितीयं विशेषणम्। अशेषफलदातारम् इति प्रथमं विशेषणम्, भवाब्धितरणे तरिम् इति द्वितीयं विशेषणम्। अशेषफलदातारं भवाब्धितरणे तरिम् शेषभूषणं प्रार्थये इति तत्र अन्वयः। तत्र प्रथमं यत् विशेषणवाचकं पदमस्ति अशेषफलदातारं, तस्य कः अर्थः इति चेत् अशेषः न शिष्यते इति अशेषः। तन्नाम कः अर्थः? न शिष्यते इति अशेषः सम्पूर्णम् इत्यर्थः। आशेषः नाशेषः किमपि न शिष्टः, सम्पूर्णं समग्रम् इत्यर्थः। अशेषफलदातारं तन्नाम स्वल्पं स्वल्पं फलं प्रयच्छति इति न। अस्माभिः यद्यत् प्रार्थ्यते तत् सर्वं ददाति परमेश्वरः। अशेषफलं ददाति, अतः अशेषफलदाता भवति परमेश्वरः। स्वल्पं स्वल्पम् इति न, सम्पूर्णं फलं सः प्रयच्छति। न शिष्यते इति अशेषः। अशेषशब्दस्य सम्पूर्णम् इत्यर्थः। सम्पूर्णफलस्य दातारं परमेश्वरं। पुनः भवाब्धितरणे तरिं। भवः, भवः नाम संसारः, अब्धिः नाम कः? अब्धि शब्दस्य अर्थः समुद्रः। समुद्रः अब्धिः। भवरूप अब्धेः समुद्रस्य तरणे पारं कर्तुं तरिं। तरि शब्दस्य कः अर्थः? अत्रैव अस्ति, नावम् इत्यर्थः। भवरूप अब्धेः तरणार्थं पारार्थं तरिं, तरि सदृशम् अस्ति परमेश्वरः। तरि सदृशः अस्ति परमेश्वरः। तादृशशेषभूषणम् भवरूप अब्धेः तरणार्थं यः साहाय्यं करोति, यथा नावम् अस्माकं कृते साहाय्यं करोति, एकस्मात् तटात् अपरतटतरणार्थं यथा नावं साहाय्यं करोति, तद्वत् एषः परमेश्वरः भवरूप अब्धेः समुद्रस्य तरणार्थं परमेश्वरः साहाय्यं करोति। तादृश परमेश्वरम् अहं प्रार्थये, प्रार्थनां करोमि। अशेषफलदाता अस्ति परमेश्वरः, किञ्च सः परमेश्वरः भवाब्धितरणे तरिं नाव सदृशम् अस्ति, नाववत् नावम् इव अस्ति परमेश्वरः। तादृशं शेषभूषणं, शेषः भूषणं यस्य, शेषभूषणं शिवं प्रार्थये, अहं प्रार्थनां करोमि। कुतः करोमि? शेषाशेषार्थलाभार्थम्। अत्र अस्ति कश्चन विशेषः, शेषाशेषार्थलाभार्थम्। अत्र पश्यन्तु, शेषः, शेषः नाम अत्र पतञ्जलिः, आदिशेषः। पतञ्जलिः आदिशेषस्य अवतारः इति प्रतीतिः अस्ति, अतः अत्र शेषः नाम पतञ्जलिः। तस्य पतञ्जलेः अशेषाः, अशेषाः समग्राः सम्पूर्णाः, तेन ये अर्थाः प्रतिपादिताः, सिद्धान्ताः प्रतिपादिताः, अर्थाः, अर्थाः नाम सिद्धान्ताः, तेषां लाभार्थं पतञ्जलिना महाभाष्ये व्याकरणसम्बद्धाः अनेकाः विषयाः उपस्थापिताः, सिद्धान्ताः उपस्थापिताः। तेषां सर्वेषां ज्ञानं यदि भवति चेत् मया नाम कौण्डभट्टेन नूतनः ग्रन्थः
रचयितुं शक्यते। यदि पतञ्जलिना के सिद्धान्ताः उक्ताः इति ज्ञानं यदि न भवति चेत् सः ग्रन्थस्य निर्माणं कर्तुं न शक्नोति, सुतरां न शक्नोति। अतः पतञ्जलिना के सिद्धान्ताः उक्ताः तेषां ज्ञानं गौडभट्टस्य अवश्यं स्यादेव। अतः सः प्रार्थनां करोति शेषस्य पतञ्जलेः ये अशेषाः समग्राः अर्थाः सिद्धान्ताः उक्ताः तेषां लाभार्थं प्राप्त्यर्थं ज्ञानार्थम् अहं शेषभूषणं प्रार्थये। तूष्णीमहं नमस्कारं न करोमि। यत् मम नमस्कारकरणे कश्चन हेतुः वर्तते। कः हेतुः इति चेत् पतञ्जलिना महाभाष्यं प्रणीतं। तत्र महाभाष्ये व्याकरणसम्बद्धाः बहवः विषयाः निरूपिताः सन्ति। तेषां सर्वेषामपि ज्ञानं मम कृते स्यात्, तदानीमेव अहं ग्रन्थस्य निर्माणं कर्तुं शक्नोमि। अतः तेषां सिद्धान्तानां ज्ञानार्थं प्राप्त्यर्थम् अहं शेषभूषणं परमेश्वरं प्रार्थयामि, तं पुनः पुनः नमस्करोमि। सः एव सहायं करोति। परमेश्वरः एव आश पतञ्जलिना ये अंशाः उक्ताः तेषां ज्ञानार्थं परमेश्वरः साहाय्यं करोति। अतः अशेष फलदातारं भवाब्धितरणे तरिं शेषभूषणं शेषार्थलाभार्थं प्रार्थये। अत्र शेषशब्दः त्रिधा आगतः। अशेष अत्र अस्ति शेषः, पुनः अत्रापि अस्ति शेषः, अत्रापि अस्ति शेषः, परन्तु त्रयाणामपि अर्थः भिन्नः एव। अत्र अशेषशब्दस्य असम्पूर्णः इत्यर्थः, अत्र शेषशब्दस्य पतञ्जलिः इत्यर्थः, अत्रापि अशेषशब्दस्य सम्पूर्णं समग्रम् इत्येव अर्थः। पुनः अत्रापि अस्ति शेषः, शेषः अत्र आदिशेषः। आहत्य शेषशब्दः चतुर्वारम् आगतः। अत्र शेषः पतञ्जलिः, अत्र शेषः आदिशेषः, अत्र अशेषः, अशेषः नाम सम्पूर्णः, अत्रापि अशेषशब्दस्य सम्पूर्णम् इत्यर्थः। ज्ञायते वा? भवाब्धितरणे तरे, भवः नाम संसारः, संसार रूप अब्धिः, अब्धिः नाम समुद्रः, संसार रूप समुद्रस्य तरणार्थं कः सहायं करोति? परमेश्वरः सहायं करोति। आहत्य लोके समुद्रस्य तरणार्थम् अस्माभिः नौः उपयोगः क्रियते। तत्र नौः उपयोगं कृत्वा समुद्रस्य एकस्मात् तटात् अपरस्मिन् तटं प्रति गम्यते। तत्र साहाय्यं करोति नौः। यथा नौः समुद्रस्य तरणार्थं साहाय्यं करोति तद्वत् परमेश्वरः संसाररूपसमुद्रस्य तरणार्थं साहाय्यं करोति। अत्र उपमान उपमेय भावः अस्ति। शिवः परमेश्वरः इस् इक्वल् टु शिवः। अत्र उपमान उपमेय दृष्टान्तः दार्ष्टान्तिकभावः अस्ति, उभयं मिलित्वा अत्र भवाब्धितरणे तरिं शेषभूषणम्। प्रकृते भवरूपसमुद्रस्य तरणार्थं कः साहाय्यं करोति? परमेश्वरः। परमेश्वरं विना वयम् अत्र संसारे एकं स्थलात् स्थलं गन्तुं वयं न शक्नुमः। तस्य अनुग्रहः सर्वदा भवेदेव। अतः तादृश भवाब्धितरणे तरिं परमेश्वरम् अहं प्रार्थयामि। कुतः? शेषार्थलाभार्थं। पतञ्जलिना ये सिद्धान्ताः उक्ताः तेषाम् अवगमनार्थम् अहं प्रार्थयामि, प्रार्थनां करोमि। तेषां ज्ञानं सम्पूर्णतया मम कृते स्यात्, तदानीमेव अहं किमपि वक्तुं शक्नोमि। ग्रन्थं वा अर्थं वा अहं वक्तुं शक्नोमि। यदि पाणिनिना किमुक्तं, कात्यायनेन किमुक्तं, महाभाष्यकारेण किमुक्तम् इति ज्ञानमेव न भवति, अहं कथं ग्रन्थविरचनं कर्तुं शक्नोमि? न शक्नोमि। अतः तस्य प्राप्त्यर्थं तादृश अर्थानाम् अवबोधनार्थं परमेश्वरम् अहं प्रार्थये। ज्ञायते वा?
आमा आमा संशयाः सन्ति वा? न महोदय। भवद्भिः लेखनीयम्। इदानीं पुनः नोट्स् इत्यादिकं न दीयते। यद्यद् दिने पाठ्यते तस्य सर्वेषामपि नोट्स् भवद्भिः तद्दिने एव कर्तव्यम्। पुनः दिनद्वयात् अनन्तरं कुर्मः, पुनः रेकार्ड् श्रुत्वा कुर्मः इति चेत् नास्ति। एकं पुस्तकं स्वीकरणीयम्। युष्माकं सीनियर्स् ये सन्ति ते सर्वेपि एवमेव पठितवान्। अतः यद्यद् पाठ्यते तत् सर्वं विलिख्यैव स्थापनीयम्, अन्यथा नागच्छति शास्त्रं। व्याकरणशास्त्रं वा भवतु अन्यत् किमपि शास्त्रं वा भवतु, लेखनं सम्यक् प्राक्टीस् करणीयम्। यतोहि बहूनां कृते लेखने कश्चन असौकर्यं भवत्येव। यतोहि इतः इतः किञ्चित् शृण्वन्ति, परन्तु कथनम् अन्यत् भिन्नं, कथनं भिन्नं, लेखनं भिन्नं। सम्भाषणं कथञ्चित् वयं कर्तुं शक्नुमः, परन्तु विषयाणां लेखनम् इति चेत् तत्र कश्चन क्लेशः भवत्येव। अतः रेकार्ड् शृण्वन्तु, पुनः पुनः शृण्वन्तु। मया यदुच्यते तदेव लिखन्तु, चिन्ता नास्ति। किमपि भिन्नं लेखनीयम् इति नास्ति। अतः तद् श्रुत्वा नोट्स् भवन्तः अवश्यं प्रिपेर् करणीयमेव, एक्साम् निमित्तम् अथवा ज्ञानार्थं वा। अस्तु, इत्थञ्च प्रथमं सः विष्णोः स्तवनं करोति, पुनः अत्र द्वितीयश्लोके सः परमेश्वरस्य नमस्कारं करोति। पुनः तृतीयश्लोकः अपि अस्ति। अत्र सः प्रतिज्ञां करोति। अस्मिन् श्लोके मङ्गलश्लोके अत्रापि नमस्कारपूर्वकं मङ्गलमपि करोति, किञ्च सः प्रतिज्ञा, भीष्मः यथा प्रतिज्ञां करोति तद्वत् कौण्डभट्टः अपि अस्मिन् मङ्गलश्लोके प्रतिज्ञा करोति। किमिति प्रतिज्ञां करोति इति चेत् पाणिन्यादिमुनीन् प्रणम्य पितरं रङ्गोजिभट्टाभिधं द्वैतध्वान्तनिवारणादिफलिकां पुंभाववाग्देवतां धुण्ढिं गौतमजैमिनीय वचनव्याख्यातृभिः दूषितां सिद्धान्तान् उपपत्तिभिः प्रकटये, तेषां वचः दूषये। पाणिन्यादिमुनीन् प्रणम्य पितरं रङ्गोजिभट्टाभिधं द्वैतध्वान्तनिवारणादिफलिकां पुंभाववाग्देवतां धुण्ढिं गौतमजैमिनीय वचनव्याख्यातृभिः दूषितान् सिद्धान्तान् उपपत्तिभिः प्रकटये, तेषां वचः दूषये। श्लोकस्य उत्तरार्धभागेन सः प्रतिज्ञां करोति। पूर्वत्र तावत् नमस्कारमेव करोति। नमस्कारं कृत्वा अनन्तरम् अहं किं कर्तुम् उद्युक्तः अस्मि, किं करोमि अहम् इति सः स्पष्टं कथयति। अन्वयः कथम् इति चेत् अन्वयोऽपि अत्रैव अस्ति, चिन्ता नास्ति अस्माकं कृते। पाणिन्यादिमुनीन् द्वैतध्वान्तनिवारणादिफलिकां पुंभाववाग्देवतां रङ्गोजिभट्टाभिधं पितरं धुण्डिं प्रणम्य। एतावत् पूर्वभागः। पुनः उत्तरभागः अनन्तरं पश्यामः। अत्र सर्वादौ त्रयाणां कृते सः नमस्कारं करोति। प्रथमश्लोके विष्णोः, द्वितीयश्लोके परमेश्वरस्य, अत्र तृतीयश्लोके सर्वादौ पाणिन्यादिमुनीन्। आदिशब्देन पाणिनिः, कात्यायनः, पतञ्जलिः। पूर्वत्र श्लोके सः पतञ्जलेः नमस्कारं न करोति, केवलं तस्याः तेन उक्ताः ये सिद्धान्ताः तेषां ज्ञानं भवतु इति परमेश्वरस्य कृते नमस्कारं करोति। अस्मिन् श्लोके पाणिनिः, कात्यायनः, पतञ्जलिः इति त्रयाणां कृतेपि नमस्कारं करोति। पाणिन्यादिमुनीन्, पाणिनि, कात्यायन, पतञ्जलिः इति त्रयाणामपि मुनीन् द्वैतध्वान्तनिवारणादिफलिकां पुंभाववाग्देवतां रङ्गोजिभट्टाभिधं पितरं
तस्य पितुः कृते नमस्कारं करोति। एषः कौण्डभट्टः। कौण्डभट्टस्य पितुः नाम भवति रङ्गोजिभट्टः। कौण्डभट्टस्य पिता भवति रङ्गोजिभट्टः। तस्य रङ्गोजिभट्टस्य कृतेपि अत्र नमस्कारं करोति। अभिदा, अभिदा नाम नाम इत्यर्थः। रङ्गोजिभट्टाभिदम्। तस्य पितुः कृते विशेषणद्वयं सः कथयति। किमिति? द्वैतध्वान्तनिवारणादिफलिकां पुंभाववाग्देवताम्। अत्र तात्पर्यार्थः किमिति चेत् सः पितुः कृते नमस्कारं करोति। तस्य पिता कीदृशः इति चेत् सः सरस्वत्याः अवतारभूतः। सः रङ्गोजिभट्टः यः पिता अस्ति सः साक्षात् सरस्वत्याः अवतारभूतः। तदेव सः कथयति। सा च सरस्वती कीदृशी अस्ति? द्वैतध्वान्तनिवारणादिफलिकां। द्वैतसिद्धान्तः अद्वैतसिद्धान्तः इति सिद्धान्तद्वयम्। तत्र प्रायः एषः रङ्गोजिभट्टः अद्वैतसिद्धान्तस्य प्रतिपादकः आसीत्। पुनः द्वैतसिद्धान्तः कः अद्वैतसिद्धान्तः कः इति विचारः मास्तु। उभयमपि सिद्धान्तः, अद्वैतवेदान्तः इति अस्ति, द्वैतवेदान्तः इति अस्ति। एषः रङ्गोजिभट्टाभिदः द्वैतमतं सः सर्वदा खण्डयति स्म, अद्वैतमतमेव सर्वदा सः उपस्थापयति स्म। अतः द्वैत एव ध्वान्तः। एषः अद्वैतमतस्य उपस्थापकः आसीत्। सर्वदा द्वैतमतं एषः खण्डयति स्म। ततश्च अस्य मते द्वैत एव ध्वान्तः। ध्वान्तः नाम अन्धकारः। द्वैत एव ध्वान्तः अन्धकारः। तादृश अन्धकारस्य विनाशिकां द्वैत ध्वान्त निवारणादिफलिका द्वैत रूप अंधकारस्य विनाशिकाम् इत्यर्थः। पुंभाव वाग्देवता। पुंभाव वाग्देवताम् इत्यस्य कः अर्थः? पुरुष शरीरधारिणी। सरस्वती ಬೇರೆ, ಪುರುಷ ಬೇರೆ. ಆದರೆ ಈ ಕೌಂಡಭಟ್ಟ ಹೇಗಿದ್ದ ಅಂತ ಕೇಳಿದ್ರೆ ಪುರುಷ ಶರೀರಂ ಧರತಿ ಸ್ಮ. ಸರಸ್ವತಿಯೇ ಮೂರ್ತಿರೆತ್ತಂತೆ ಇವನು ಇದ್ದನು. ಸರಸ್ವತಿ ಅಂತ ಹೇಳಿದ್ರೆ ಅವಳು ವಿದ್ಯಾ ದೇವತೆ. ಆದ್ರೆ ನಮ್ಮ ಕೌಂಡಭಟ್ಟನ ತಂದೆ ಯಾರಿದ್ದಾರೆ ರಂಗೋಜಿಭಟ್ಟ, ಅವನು ಸಾಕ್ಷಾತ್ ದೇವಿಯ ಸರಸ್ವತಿಯ ದೇಹವನ್ನು ಅವನು ತಳೆದಿದ್ದನು. ಸರಸ್ವತಿಯ ರೂಪವೇ ಅವನು ತಳೆದಂತೆ ಇದ್ದನು. ಸೊ ಪುರುಷ ಶರೀರಧಾರಿಣಿ ಏನಂ ಇತ್ಯರ್ಥಃ. ಅತ್ರ ಯದ್ಯಪಿ ಸ್ತ್ರಿಯಾಮಸ್ತಿ ದ್ವೈತ ಧ್ವಾಂತ ನಿವಾರಣಾದಿ ಫಲಿಕಾ ಪುಂಭಾವ ವಾಗ್ದೇವತಾ ರಂಗೋಜಿಭಟ್ಟಾಭಿದಂ ಪಿತರಂ ಇತ್ಯರ್ಥಃ. ತತಶ್ಚ ಸರಸ್ವತ್ಯಾಹ ಅವತಾರಭೂತ ರಂಗೋಜಿಭಟ್ಟಾಭಿದಂ ಪಿತರಂ. ज्ञायते वा? सः सर्वदा द्वैतमतस्य खण्डनं करोति स्म। यतो अतः तस्य अनुरोधेन द्वैतः अन्धकारः ध्वान्तः भवति स्म। ततश्च तादृश अन्धकारस्य सर्वदा निवारणे सः उद्युक्तः भवति स्म। अद्वैतसिद्धान्तान् एव रङ्गोजिभट्टः उपपादयति स्म। अतः तादृश अन्धकारस्य विनाशिका पुंभाव वाग्देवता पुरुष शरीरधारिणी अर्थात् सरस्वत्याः अवतारभूतां रङ्गोजिभट्टाभिदं पितरं प्रणम्य तस्याः कृतेपि नमस्कारं कृत्वा. ज्ञायते वा एतद्विशेषणद्वयं? पुनः वक्तव्यं चेत् वदामि, चिन्ता नास्ति. एतद्वयमपि द्वैतध्वान्तनिवारणादिफलिका पुंभाव वाग्देवता रङ्गोजिभट्टाभिदं द्वयमपि रङ्गोजिभट्टस्य विशेषणमेव, न तु साक्षात् सरस्वत्याः. तादृश पुंभाव वाग् सरस्वत्याः अवतारभूतः एषः इत्यर्थः. ज्ञायते वा? आं महोदय.
आं महोदय। इत्थञ्च पाणिन्यादिमुनीन् प्रणम्य द्वैतध्वान्तनिवारणादिफलिका पुंभाववाग्देवता रङ्गोजिभट्टाभिधं पितरं प्रणम्य द्वयोः कृते नमस्कारः जातः। पुनः ढुण्ढिं, कः एषः ढुण्ढिः इति चेत् गणेशः इत्यर्थः। ढुण्ढति विघ्नान् अन्विष्य नाशयति। गणेशः किं करोति? विघ्नान् अन्विष्य नाशयति। केवलं विघ्नाः कदाचित् भवन्ति चेत् सः नाशयति इति न। यत्र यत्र विघ्नाः भवन्ति तत्र सर्वत्रापि सः विनाशं करोति। विघ्नान् अन्विष्य यः नाशयति स एव ढुण्ढिः। ढुण्ढिः नाम गणेशः। ढुण्ढि शब्दस्य एषः विग्रहः। ढुण्ढति तन्नाम विघ्नान् अन्विष्य नाशयति इति ढुण्ढिः। ढुण्ढिः नाम गणेशः। इत्थञ्च पाणिन्यादिमुनि पुनः रङ्गोजिभट्टाभिधं पितरं ढुण्ढिं प्रणम्य। त्रयाणां कृते अत्र नमस्कारः। पाणिनि कात्यायन पतञ्जलीनां कृते नमस्कारं करोति, पितुः कृते नमस्कारं करोति, गणेशस्य कृते नमस्कारम् अत्र करोति। प्रणम्य किम् अहं करोमि इति चेत् गौतम जैमिनीय वचन व्याख्यातृभिः दूषिता। तत्र गौतमः कश्चन अस्ति, जैमिनिः इति कश्चन अस्ति। गौतमेन किं कृतम् इति चेत् गौतममहर्षिणा न्यायसूत्राणां रचनं कृतं। न्यायसूत्राणां प्रणेता अस्ति गौतमः। जैमिनिना किं कृतम् इति चेत् जैमिनिना मीमांसा सूत्राणि प्रणीतानि। गौतमः पुनः जैमिनिः। गौतमः न्यायसूत्राणां प्रणेता अस्ति, जैमिनिः मीमांसा सूत्राणां प्रणेता अस्ति। तत्र गौतम जैमिनीय वचन व्याख्यातारः तादृशसूत्राणि गौतमेन प्रणीतानि यानि न्यायसूत्राणि, जैमिनिना प्रणीतानि यानि मीमांसा सूत्राणि, तेषां व्याख्यानं बहुभिः कृतमस्ति। बहुभिः दार्शनिकैः, नैयायिकैः, मीमांसकैः तेषां व्याख्यानं कृतमस्ति। व्याख्यानकरणसन्दर्भे व्याकरणसिद्धान्ताः तैः स्वीक्रियन्ते। व्याकरणविचाराः तैः स्वीकृताः। स्वीकृत्य व्याकरणविषयाः तत्र खण्डिताः। तैः जैमिनीय वचन, जैमिनीय सूत्राणि स्वीकृत्य यैः व्याख्यानं कृतं, न्यायसूत्राणि स्वीकृत्य यैः व्याख्यानं कृतं, व्याख्यानकरणसन्दर्भे व्याकरणविषयाः अपि तत्र स्वीकृताः। स्वीकृत्य व्याकरणविषयाः तैः खण्डिताः। इदानीम् एषः कौण्डभट्टः किं करोति? गौतम जैमिनीय वचन व्याख्यातृभिः दूषितान् सिद्धान्तान् तैः स्वविचार उपस्थापनावसरे व्याकरण विषयान् स्वीकृत्य यत् खण्डनं कृतं, ते ये व्याकरण विषयाः सन्ति ते विषयाः पुनः मया उपस्थाप्यन्ते। यतोहि तैः खण्डिताः खलु, वैयाकरण सिद्धान्ताः तैः खण्डिताः। खण्डितान् तान् सिद्धान्तान् अहं पुनः स्थापयामि, उपस्थापयामि। तेषां वचनम् असम्यक् इति अहं प्रतिपादयामि। अत्र गौतमस्य उपरि साक्षात् प्रहारः नास्ति, आरोपः नास्ति। जैमिनेः उपरि अपि आरोपः नास्ति। तेषां सूत्राणां स्वीकृत्य यैः व्याख्यानं कृतं, खण्डदेवः, कुमारिलभट्टः प्रभृतयः, तेषां सूत्राणां व्याख्यानं तैः क्रियते। व्याख्यानकरणसमये व्याकरणविषयाः अपि तैः स्वीकृताः भवन्ति। व्याकरणविषयान् स्वीकृत्य व्याकरणविषयाः तैः खण्डिताः, खण्डदेवैः, कुमारिलभट्टैश्च। इदानीम् अहं किं करोमि? भूषणसारग्रन्थे तेषां खण्डदेव कुमारिलभट्टानां यानि वचांसि सन्ति तानि अहं खण्डयामि। तैः व्याकरणविषयः खण्डितः खलु, अतः खण्डितान् तान् अंशान् अहं पुनः उपस्थापयामि।
गौतम जैमिनीय वचन व्याख्यातृभिः दूषितान् सिद्धान्तान् व्याकरण सिद्धान्तान् उपपत्तिभिः प्रकटये। उपपत्तिः नाम युक्तिः, युक्तिभिः प्रमाणैः अहं प्रकटये उपस्थापयामि। तावदेव न करोमि, तेषां वचः दूषये। एतद् कोर्ट् इव भवति। एकः पुनः प्रूव् करोति कञ्चित् अंशं, पुनः तस्य खण्डनं करोति, पुनः मण्डनं करोति, पुनः खण्डनं करोति। तद्वदेव अत्र कलहः एव अस्ति। अहं किं करोमि, व्याकरणसिद्धान्तान् उपस्थापयामि, एवमेव तेषां ये व्याख्याकर्तारः सन्ति तेषां वचः दूषये, पुनः खण्डयामि। आहत्य किमहं करोमि, व्याकरणसिद्धान्तान् युक्तिभिः अहम् उपपादयामि इति सः प्रतिज्ञां करोति अस्मिन् श्लोके। ज्ञायते वा? गौतम जैमिनीय वचन, अत्र वचन शब्दस्य सूत्रम् इत्यर्थः। गौतम जैमिनीय वचन सूत्राणां ये व्याख्यातारः सन्ति, खण्डदेव कुमारिल भट्ट प्रभृतयः, तैः दूषितान् खण्डितान् व्याकरण सिद्धान्तान् उपपत्तिभिः युक्तिभिः अहं प्रकटये उपस्थापये। तेषां व्याख्यातारः ये सन्ति खण्डदेव प्रभृतयः, तेषां वचः दूषये, अहं खण्डयामि अस्मिन् ग्रन्थे इत्यर्थः। किं करोति सः, किं लिखति अस्मिन् ग्रन्थे इति क्यूरियासिटी भवति खलु, तस्य निवारणं करोति। अहम् एतदर्थमेव उद्युक्तः अस्मि, अतः वैयाकरणसिद्धान्तान् अत्र उपस्थापयामि। वैयाकरणसिद्धान्तान् यैः खण्डिताः, वैयाकरणसिद्धान्तान् ये खण्डयन्ति तेषां वचः अहं खण्डयामि इति अत्र सः कथयति। पाणिन्यादिमुनि प्रणम्य पितरं रङ्गोजि भट्टाभिधं द्वैतध्वान्त निवारणादिफलिकां पुंभाव वाग्देवतां धुन्धिं गौतम जैमिनीय वचन व्याख्यातृभिः दूषितान् सिद्धान्तान् उपपत्तिभिः प्रकटये, तेषां वचः दूषये। व्याख्यातारः सूत्राणां ते व्याख्यातारः ये सन्ति खण्डदेव कुमारिलभट्टाः, तेषां वचः दूषये। व्याख्यान गौतम जैमिनीय विषये तत्र क्लेशः एव नास्ति। तेषाम् उपरि विरोधः नास्ति। तेषां सूत्राणां ये व्याख्याकर्तारः सन्ति खलु, तेषां विषये एव गौतम विषये जैमिनी विषये च ग्रन्थकर्तुः आक्षेपः नास्ति, कोऽपि नास्ति। तेषां सूत्राणां व्याख्यानं यैः कृतं तेषाम् उपरि एव अत्र विरोधः। अतः तेषामेव वचः अहं दूषये, खण्डयामि। ज्ञायते वा? अत्र दुण्डिम् इत्युक्ते गणेशः एव। दुण्डिं नाम गणेशः, सत्यं। दुण्डिशब्देन गणेशः स्वीक्रियते। दुण्डिं दुण्डति विघ्नान् अन्विष्य नाशयति इति तस्य विग्रहः, दुण्डिशब्दस्य विग्रहः। अतः त्रयाणां कृते अत्र नमस्कारं ग्रन्थकारः करोति। पुनः यत् कर्तव्यम्, अत्र प्रतिज्ञामपि करोति। कुतः अहम् उद्युक्तः, भूषणसारग्रन्थस्य रचनार्थं कुतः अहम् उद्युक्तः इत्यपि अंशम् अत्र श्लोके ग्रन्थकारः कथयति। भगिनी, पुंभावत्र किमर्थम् अनुस्वारः नास्ति? मकारः अस्ति। कुत्र? पुंभाव। पुंभाव पुल्लिङ्गवत् भावः खलु, पुंभाव। अनुस्वारः मकारः अस्ति, अनुस्वारः नास्ति। अनुस्वारस्य इ परस्वरे। अनुस्वारस्य इ परसवर्णः इत्यनेन परसवर्णः तत्र। धन्यवादः। अस्तु श्लोकार्थः ज्ञातो वा? अस्तु, पुनः अग्रे गच्छामः। एकवारं चतुर्थः श्लोकः। प्रथमः एषः श्रीलक्ष्मीरमण, पुनः द्वितीयः अस्ति अशेष फलदातारम् इति द्वितीयः श्लोकः,
पाणिन्यादिमुनीनिति तृतीयः मङ्गलश्लोकः। चतुर्थः श्लोकः अत्र तु सरलमेव अस्ति। नत्वा गणेशपादाब्जं गुरूनथ सरस्वती श्रीकौण्डभट्टः कुर्वेहं वैयाकरणभूषणम्। गणेशपादाब्जं गुरून् अथ सरस्वती च नत्वा अहं श्रीकौण्डभट्टः वैयाकरणभूषणं कुर्वे। गणेशपादाब्जं कः अर्थः? गणेशस्य पादः गणेशपादरूपम् अब्जम्। अब्जशब्दस्य कः अर्थः? कमलं कमलं। गणेशपादरूपम् अब्जं कमलं गुरु तस्य ये गुरवः सन्ति कौण्डभट्टस्य गुरवः तान् गुरून् पुनः अथ सरस्वती पुनः सरस्वती वाग्देवतां सरस्वती नत्वा नमस्कारं कृत्वा अहं श्रीकौण्डभट्टः ग्रन्थस्य रचयिता यः अस्ति अहं श्रीकौण्डभट्टः वैयाकरणभूषणम् इति ग्रन्थं कुर्वे निर्माणं करोमि रचनां करोमि। गणेशपादाब्जं पुनः गुरु अथ सरस्वती अत्रापि त्रयाणां कृते नमस्कारं करोमि। नत्वा अहं श्रीकौण्डभट्टः वैयाकरणभूषणं कुर्वे करोमि इत्यर्थः। पुनः पुनः सर्वेषां कृतेपि नमस्कारं करोमि। आदौ विष्णोः पुनः शिवस्य पुनः मुनित्रयं नमस्करोति पुनः पितुः कृते नमस्कारं करोति गणेशस्य कृते नमस्कारं करोति पुनः गणेशस्य कृते तस्य चरणयोः कृते नमस्कारं करोति गुरुभ्यः नमस्करोति सरस्वत्याः कृते नमस्कारं कृत्वा सः ग्रन्थरचनां करोति। यतोहि यदि अस्माभिः तथा क्रियते मङ्गलं कृत्वा ग्रन्थं विरच्यते तर्हि विघ्नाः नायान्ति ग्रन्थस्य सम्पूर्णता भवति इति विश्वासः। अतः पुनः पुनः ग्रन्थकारः सर्वेषां कृतेपि नमस्कारं वारं वारं करोति। नत्वा गणेशपादाब्जं गुरूनथ सरस्वती श्रीकौण्डभट्टः कुर्वेहं वैयाकरणभूषणम् इति एतावत् पर्यन्तमपि कौण्डभट्टस्यैव मङ्गलश्लोकः। यदि पुस्तकम् अस्ति चेत् तत्र ग्रन्थे पश्यन्तु पुनः एकः श्लोकः अस्ति मङ्गलश्लोकः अस्ति। अग्रे फणिभाषितभाष्याब्धेः शब्दकौस्तुभ उद्धृतः तत्र निर्णीत एवार्थः संक्षेपेणेह कथ्यते इति श्लोकः अस्ति। एषः श्लोकः न कौण्डभट्टविरचितः किन्तु वैयाकरणमतोन्मज्जनम् इति ग्रन्थस्य अयं मङ्गलश्लोकः अस्ति। यतोहि तस्य व्याख्यानं खलु भूषणसारे ग्रन्थकारः करोति। अतः वैयाकरणमतोन्मज्जनम् इति ग्रन्थे भट्टोजीदीक्षितेन यत् मङ्गलपद्यं लिखितं तस्यापि उल्लेखः अनेन क्रियते। अतः श्वः एतत् पठामः। पुस्तकं कथञ्चित् सम्पादयन्तु। पुस्तकं विना सर्वमपि विलिख्य अत्र दर्शयितुं न शक्यते। अतः पुस्तकं कथञ्चित् आनयन्तु। अत्र तु अद्य ये श्लोकाः पाठिताः तेषाम् अत्रैव अस्ति प्रेजेण्टेशन् अस्ति। अतः श्वः